ओम देवं बालगजाननं वन्दनं देवेभ्यमानं फलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदाम् ओं गज गज गणेशाय वरप्रदाय लक्ष्मी कुबेर मंत्रसिद्धिं कुरु कुरु ओं ध्यायेत् गणेशं वरगुणितं ध्यानसंस्थं त्रिनेत्रम् एकं देवम् अनेकं वरमरुचितं देवदेव प्रसन्नं शृण्वाद्दण्डाढ्य अण्डोज्जलतमजालोलवत्तालजालं श्रीमन्तं विघ्नराजं सकलसुखकरं श्रीगणेशं नमामि सकलसुखकरं श्रीगणेशं नमामि ओं त्रीं ह्रीं ऐं ह्रीं नां स्वां सं शरणभा वणवरसरा सौ क्लीं ह्रीं श्रीं ओं स्वाहा ओं त्रीं ह्रीं ऐं ह्रीं नां स्वां सं शरणभा वणवरसरा सौ क्लीं ह्रीं श्रीं ओं स्वाहा ओं त्रीं ह्रीं ऐं ह्रीं नां स्वां सं शरणभा वणवरसरा सौ क्लीं ह्रीं श्रीं ओं स्वाहा जातवेदसे शर्वाम सोमभ्रातीतो निदादिवेदः सरः वर्धित दुर्गाणभिस्वानभेव सिन्धुं दुर्दात्यग्निः आमग्निवर्णां तपसाध्वनं तीं वैरोचिनीं कर्मफले चतुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ओं जातवेदसे शृणुमः सोमराधेतो निदादिवेदः सनः वर्धित दुर्गाणभिस्वानभेव सिन्धुं दुर्दात्यग्निः आमग्निवर्णां तपसाध्वनं तीं वैरोचिनीं कर्मफले चतुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसदरसे नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ओं जातवेदसे ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमो नमः लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीबोधसमस्तदेविनतां लोके कलिपां कुरां श्रीमन्मन्त्रकटाक्षलब्धविद्रुमेन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बनीं सरसिजां देवगन्धप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर् सरस्वती श्रीलक्ष्मी वरलक्ष्मी च प्रसन्ना मम सर्वदा सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते घोरघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्रूपेभ्यः सर्वमघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्रूपेभ्यः ओं त्र्येकान्ताय कल्याणधीरधीर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् नमोऽस्तु सर्पेभ्यो नमः एके च पृथ्वीमनो यन्त्रेक्षे दिविदेभ्यो सर्पेभ्यो नमः ओं ऐं वदवद्भाग्वाधिनी सरस्वती देवी नमः स्वाहा ऐं वदवद्भाग्वाधिनी सरस्वती देवी नमः स्वाहा आपदामुपवर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते कृष्णायां दशञ्जां दवासरे पूर्वाभाद्रप्रभूतायां मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कारणीभराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते ॐ ऐं ब्रह्मचारिण्यै नमः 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 ऐं ब्रह्मचारिण्यै नमः ॐ ऐं ब्रह्मचारिण्यै नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्ती धनुजाय सार्वभौमाय मङ्गलं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते ओं ऐं ह्रीं क्लीं भूर्भुवस्वः ओं दत्तवत्रवडेन्यं गोदेवच्छिमहि धियो यो नः प्रचोदयात् ओं ऐं ह्रीं क्लीं भूर्भुवस्वः दत्तवत्रवडेन्यं गोदेवच्छिमहि धियो यो नः प्रचोदयात् ओं ऐं ह्रीं क्लीं भूर्भुवस्वः ओं दत्तवत्रवडेन्यं गोदेवच्छिमहि धियो यो नः प्रचोदयात् सर्वबाधापरिशमनं त्रैलोक्यकेश्वरी एवमेव त्वया कार्यमस्मद्वैर्विनाशनं ओं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा करोतु स्नानः शुभेतीश्वरी शुभानि पुत्राण्यकेहन्तु आपदः करोतु स्नानः शुभेतीश्वरी शुभानि पुत्रा यकेहन्तु आपदः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते।